विश्वक्सेनो जनार्दनः। वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः। लोकाध्यक्षसुराध्यक्षो धर्माध्यक्षकृताकृतः। चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः। भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः। अनघो विजयो जेता विश्वयोनिः पुनर्वसुः। उपेन्द्रो वामनः प्रांशो रमोघः शुचिरोर्जितः। अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः। वेद्यो वैद्य सदा योगी वीरः माधवो मधुः। अतीन्द्रियो महामायो महोत्साहो महाबलः। महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः। अनिर्देशो श्रीमानमेयात्मा महादिदृक्। महेश्वासो महीभर्ता श्रीनिवास सताङ्गतिः। अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः। मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः। हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः। अमृतः सर्वदृक्सिंहः सन्धाता सन्निवान्तिरः। अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरार्यः। गुरुर्गुरुतमो धाम सत्यसत्यपराक्रमः। निमिषो निमिषश्रग्वी वाचस्पतिरुदारधीः। अग्रणीर्धाम।